श्रीदशावतारस्तुतिः। नामस्मरणादन्योपायं न हि पश्यामो भवतरणे। राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे। वेदोद्धार विचारमते सोमकदानव संहरणे। मीनाकार शरीर नमो भक्तं ते परिपालय मां। मन्थानाचलधारण हेतो देवासुर परिपाल विभो। कूर्माकार शरीर नमो भक्तं ते परिपालय मां। भूचोरकहर पुण्यमते क्रीडोद्धृत भूदेव हरे। क्रूडाकार शरीर नमो भक्तं ते परिपालय मां। हिरण्यकशिपछेदन हेतो प्रह्लादाभयधारण हेतो। नरसिंहाच्युतरूप नमो भक्तं ते परिपालय मां। भवबन्धन हर विततमते पादोदकविहताघतते। वटुपटुवेश मनोज्ञ नमो भक्तं ते परिपालय मां। क्षितिपतिवंशक्षयकरमूर्ते क्षितिपतिकर्ताहरमूर्ते। भृगुकुलराम परेश नमो भक्तं ते परिपालय मां। सीतावल्लभदाशरथे दशरथनन्दन लोकगुरो। रावणमर्दन राम नमो भक्तं ते परिपालय मां। कृष्णानन्त कृपाजलधे कंसारे कमलेश हरे। कालीयमर्दन लोकगुरो भक्तं ते परिपालय मां। दानवसतिमानापहर त्रिपुरविजयमर्दन रूप। बुद्धज्ञाय च बौद्ध नमो भक्तं ते परिपालय मां। शिष्टजनावन दुष्टहर खगतुरगोत्तमवाहन ते। कल्किरूप परिपाल नमो भक्तं ते परिपालय मां। नामस्मरणादन्योपायं न हि पश्यामो भवतरणे। राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे। नामस्मरणादन्योपायं न हि पश्यामो भवतरणे। राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे। वेदोद्धार विचारमते सोमकदानव संहरणे। मीनाकार शरीर नमो भक्तं ते परिपालय मां। मन्थानाचलधारण हेतो देवासुर परिपाल विभो। कूर्माकार शरीर नमो भक्तं ते परिपालय मां। भूचोरकहर पुण्यमते क्रीडोद्धृत भूदेव हरे। क्रूडाकार शरीर नमो भक्तं ते परिपालय मां। हिरण्यकशिपछेदन हेतो प्रह्लादाभयधारण हेतो। नरसिंहाच्युतरूप नमो भक्तं ते परिपालय मां। भवबन्धन हर विततमते पादोदकविहताघतते। वटुपटुवेश मनोज्ञ नमो भक्तं ते परिपालय मां। क्षितिपतिवंशक्षयकरमूर्ते क्षितिपतिकर्ताहरमूर्ते। भृगुकुलराम परेश नमो भक्तं ते परिपालय मां। सीतावल्लभदाशरथे दशरथनन्दन लोकगुरो। रावणमर्दन राम नमो भक्तं ते परिपालय मां। कृष्णानन्त कृपाजलधे कंसारे कमलेश हरे। कालीयमर्दन लोकगुरो भक्तं ते परिपालय मां। दानवसतिमानापहर त्रिपुरविजयमर्दनरूप। बुद्धज्ञाय च बौद्ध नमो भक्तं ते परिपालय मां। शिष्टजनावन दुष्टहर खगतुरगोत्तमवाहन ते। कल्किरूप परिपाल नमो भक्तं ते परिपालय मां। नामस्मरणादन्योपायं नहि पश्यामो भवतरणे। राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे। नामस्मरणादन्योपायं नहि पश्यामो भवतरणे। राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे। वेदोद्धार विचारमते सोमकदानव संहरणे। मीनाकार शरीर नमो भक्तं ते परिपालय मां। मन्थानाचलधारण हेतो देवासुर परिपाल विभो। कूर्माकार शरीर नमो भक्तं ते परिपालय मां। भूचोरकहर पुण्यमते क्रीडोद्धृत भूदेव हरे। क्रूडाकार शरीर नमो भक्तं ते परिपालय मां। हिरण्यकशिपछेदन हेतो प्रह्लादाभयधारण हेतो। नरसिंहाच्युतरूप नमो भक्तं ते परिपालय मां। भवबन्धन हर विततमते पादोदकविहताघतते। वटुपटुवेश मनोज्ञ नमो भक्तं ते परिपालय मां। क्षितिपतिवंशक्षयकरमूर्ते क्षितिपतिकर्ताहरमूर्ते। भृगुकुलराम परेश नमो भक्तं ते परिपालय मां। सीतावल्लभदाशरथे दशरथनन्दन लोकगुरो। रावणमर्दन राम नमो भक्तं ते परिपालय मां। कृष्णानन्त कृपाजलधे कंसारे कमलेश हरे। कालियमर्दन लोकगुरो भक्तं ते परिपालय मां। दानवसतिमानापहर त्रिपुरविजयमर्दनरूप। बुद्धज्ञाय च बौद्ध नमो भक्तं ते परिपालय मां। शिष्टजनावन दुष्टहर खगतुरगोत्तमवाहन ते। कल्किरूप परिपाल नमो भक्तं ते परिपालय मां। नामस्मरणादन्योपायं नहि पश्यामो भवतरणे। राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे। नामस्मरणादन्योपायं नहि पश्यामो भवतरणे। राम हरे कृष्ण हरे तव नाम वदामि सदा नृहरे। वेदोद्धार विचारमते सोमकदानव संहरणे। मीनाकार शरीर नमो भक्तं ते परिपालय मां। मन्थानाचलधारण हेतो देवासुर परिपाल विभो। कूर्माकार शरीर नमो भक्तं ते परिपालय मां। भूचोरकहर पुण्यमते क्रीडोद्धृत भूदेव हरे। क्रूडाकार शरीर नमो भक्तं ते परिपालय मां। हिरण्यकशिपछेदन हेतो प्रह्लादाभयधारण हेतो। नरसिंहाच्युतरूप नमो भक्तं ते परिपालय मां। भवबन्धन हर विततमते पादोदकविहताघतते। वटुपटुवेश मनोज्ञ नमो भक्तं ते परिपालय मां। क्षितिपतिवंशक्षयकरमूर्ते क्षितिपतिकर्ताहरमूर्ते। भृगुकुल राम परेश नमो भक्तं ते परिपालय मां। सीतावल्लभ दाशरथे दशरथ नंदन लोक गुरो रावण मर्दन राम नमो भक्तं ते परिपालय मां। कृष्णानंत कृपा जलधे कंसारे कमलेश हरे कालियमर्दन लोक गुरो भक्तं ते परिपालय मां। दानव सतिमानापहर त्रिपुर विजय मर्दन रूप बुद्धज्ञाय च बौद्ध नमो भक्तं ते परिपालय मां। शिष्ट जनावन दुष्ट हर खगतुर गौतम वाहन ते कल्कि रूप परिपाल नमो भक्तं ते परिपालय मां। नामस्मरणादन्योपायं नहि पश्यामो भवतरणे राम हरे कृष्ण हरे तव नाम बदामि सदा नृहरे।